ओम गणानान्त्वा गणपतिं नमामहे कविं कवीनामुपमश्रवत्तमं ज्येष्ठराजं ब्रह्मणस्पदान शृण्वन्नोतिभिस्सीदसादनं प्रणो देवी सरस्वती वाजेभिर्वाजनीवती धीनामवित्र्यवतु गुरुब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ओम सह तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं गातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे। ओम शान्तिः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपादो सभूमिं विश्वतो वृत्वा अत्यधिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यो उतामृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमा अथोऽज्यायागुश्च पूरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्धबुधैत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं व्यक्रामत् शासनानशने अभि तस्माद्विराड जायत विराजो अधिपूरुषः स जातो अच्छरिष्यत पश्चाब्धो मिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीराज्यं ग्रीष्म युद्ध शरद्धविः सप्तास्यासन् परिधयः त्रिसप्तसमितः कृताः देवा यज्ञं तन्मानाः अभद्रं पुरुषं पशु तयज्ञं बर्हिष प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यारचयश्च ये तस्माज्जज्ञात् सर्वहुतः संभृतं वृषधाज्ञं पशुगिस्तागुश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्माज्जज्ञात् सर्वहुतः रजस्सामानि जज्ञरे क्षमदागौ च जज्ञरे तस्माद् यजुस्तस्मादजायत तस्मादश्वा अजायन्त एके च भयादतः गावो जज्ञरे तस्माज्जाता अजावयः यत्पुरुषं व्यददुः कतिधा व्यकल्पयन् मुखं किमस्य को बाहु का भूरूपादावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरू तदस्य यद्वैश्यः शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षो शीर्षोज्योत्समवर्तत पद्भ्यां भूमित्यशस्त्रोत्रात् तथा लोकागम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचिच्य धीरः नामानि कृत्वा बिबदनुयदास्ते धाता पुरस्ताज्यमुदा जहार चक्रप्रविद्वान् प्रचिदस्य दस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः सयन्ते यत्र पूर्वे साध्यास्तन्ति देवाः अद्भ्यः सम्भूत पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तो आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृत इह भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो
बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनां तदविच्छन्ति भेदतः यो देवेभ्य आदपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुजाय ब्राह्मये रुजं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वते रीच्यते लक्ष्मीश्चपत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूप अश्विनो व्यात्तौ नित्यं मनिशाना ममं मनिशाना सर्वं मनिशाना तच्छयोरावृणीमहे गातो यज्ञाय गातो यज्ञपतये देवी स्वस्तिरस्तु नः मनुष्येभ्यः ऊर्ध्वङ्गिकादिभेषजो शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शां दिश्शान्तिः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्।